श्रीदुर्गाष्टोत्तरशतनामस्तोत्रम् ईश्वरुवाच शतनाम, शतनाम प्रवक्ष्यामि श्रीनुस्वकमलानने यस्य प्रसादमात्रेण दुर्गाप्रीता भवे सति ॐ सती, सती साध्वी भवप्रीता भवानी भवमोचनी आर्यदुर्गा जया त्रिनेत्राशूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयि सत्ता सत्यानन्दस्वरूपिणी भावनी भाव्या भव्या भव्या देव सदा गतिः शाम्भवी देवमाता चिन्ता रत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पटाम्बरपरिधाना कलमञ्जीरञ्जिनी अमेयविक्रमाक्रूरा सुन्दरी सुरसुन्दरी वन्धुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी महेश्वरी चेन्द्री कुमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा सर्ववाहनवाहना निशुम्भशुम्भहननी महिषासुरमर्दिनी मधुकैडभहन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानावघातिनी सर्वशास्त्रमयी सत्या सर्वा तथा अनेकसहस्त्रहस्ता च अनेकशस्त्रस्य धारिणी कुमारी चैककन्या च कौसोरीयुवतीयतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदुतीकराली च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं पठे नित्यं दुर्गाणां सताष्टकं नासाध्यं विधते देवी त्रिशूलोके सुपार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतिम् कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नामशताष्टकं तस्य सिद्धि भवे देवी सर्वैः सुरोवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात् गोरोचनालक्तकुम्कुमेन् सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवे सदा धारयते पुरारिः भौमावस्यानि निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् ईश्वरुवाच शतनाम प्रवक्ष्यामि स्वकमलानने यस्य प्रसादमात्रेण दुर्गा प्रीता भवेत् सती ॐ सती साध्वी भवप्रीता भा भवानी भवमोचनी आर्यदुर्गा त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा महातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता सर्वमन्त्रमयी सत्ता सत्यानन्दस्वरूपिणी अनन्ताभावनी भाव्या भव्या भव्या शांभवी देव सदा गतिः शाम्भवी देवमाता चिन्ता रत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनि अपर्णानेकवर्णा च पाटला पाटलावती पटाम्बरपरिधाना कलमञ्जीरञ्जिनी अमेयविक्रमाक्रूरा सुन्दरी सुरसुन्दरी वन्धुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी महेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा सर्ववाहनवाहना निशुम्बशुम्बहननी महिषासुरमर्दिनी मधुकैडभहन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानावघातिनि सर्वशास्त्रमयी सत्या सर्वाशस्त्रधारिणी तथा अनेकशस्त्रहस्ता च अनेकशस्त्रस्य धारिणी कुमारी चैककन्या च यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमायाजलोदरी शिवदुतीकराली च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं पठे नित्यं दुर्गाणां सताष्टकम् नासाध्यं विधते देवी त्रिशुलोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतीं कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या शताष्टकम् तस्य सिद्धि भवे देवी सर्वैः सुरवरैरपि राजानो यान्ती राज्य श्रियमवाप्नुयात् गोरोचनालक्तकुम्कुमेन् सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवे सदा धारयते पुररिः भौमावास्यानिशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् ईश्वरुवाच शतनां प्रवक्ष्यामि स्वकमलानने यस्य प्रसादमात्रेण दुर्गाप्रीता भवेत् सति ॐ सती, सती साध्वी भवप्रीता भा भवानी भवमोचनि आर्यदुर्गा जयाचार्या त्रिनेत्राशूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयि सत्ता सत्यानन्दस्वरूपिणी अनन्ताभावनी भाव्या भव्या भव्या सदा गतिः शाम्भवी देवमाता च चिन्तारत्नप्रिया सदा सर्वविद्या दक्ष दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटलापाटलावती पटाम्बरपरिधाना कलमञ्जीरञ्जिनी अमेयविक्रमाक्रूरा सुन्दरी सुरसुन्दरी बन्धुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी महेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा सर्ववाहनवाहना निशुम्बशुम्बहननि महिषासुरमर्दिनी मधुकैडभहन्त्री च चण्डमुण्डविनाशिनि सर्वासुरविनाशा च सर्वदानावघातिनि सर्वशास्त्रमयि सत्या सर्वा तथा अनेकस्रहस्ता च अनेकशस्त्रस्य धारिणी कुमारी चैककन्या च यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदुतीकराली च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं पठे नित्यं दुर्गानाम सताष्टकं नासाध्यं विधते देवी त्रिशूलोके सुपार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतीं कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नामशताष्टकं तस्य सिद्धि भवेदेवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात् गोरोचनालक्तकुम्कुमेन् सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवे सदा धारयते पुरारिः भौमावस्यानि निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् ईश्वरुवाच शतनाम प्रवक्ष्यामि स्वकमलानने यस्य प्रसादमात्रेण दुर्गाप्रीता भवेसति ॐ सती, सती साध्वी भवप्रीता भा भवानी भवमोचनी आर्यदुर्गा त्रिनेत्रा त्रिनेत्राशूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयि सत्ता सत्यानन्दस्वरूपिणी अनन्ताभावनी भाव्या भव्या भव्या, भव्या माताच, सदा गतिः शाम्भवी देवमाता चिन्ता रत्नप्रिया सदा सर्वविद्या दक्ष दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटला पाटलावती पटाम्बरपरिधाना कलमञ्जीरञ्जिनी अमेयविक्रमाक्रूरा सुन्दरी सुरसुन्दरी मातंगी च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी महेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा सर्ववाहनवाहना निशुम्भशुम्बहननी महिषासुरमर्दिनी मधुकैडभहन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानावघातिनी सर्वशास्त्रमयी सत्या सर्वा तथा अनेकशस्त्रहस्ता च अनेकशस्त्रस्य धारिणी कुमारी चैककन्या च कौसोरीयुवतीयतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदुतीकराली च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं पठे नित्यं दुर्गाणां सताष्टकं नासाध्यं विधते देवी त्रिशूलोके सुपार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतिं कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीम् पूजयेत् परया भक्त्या शताष्टकं तस्य सिद्धि देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ती राज्यश्रियमवाप्नुयात् गोरोचनालक्तकुम्कुमेन् सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवे सदा धारयते पुरारिः भौमावास्यानि सामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् ईश्वरुवाच शतनाम प्रवक्ष्यामि स्वकमलानने यस्य प्रसादमात्रेण दुर्गाप्रीता भवे सति ॐ सती, सती साध्वी भवप्रीता भवानी भवमोचनी आर्यदुर्गा त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयि सत्ता सत्यानन्दस्वरूपिणी अनन्ताभावनी भव्या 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 सदा गतिः शाम्भवी देवमाता चिन्ता रत्नप्रिया सदा सर्वविद्यादक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटलापाटलावती पटाम्बरपरिधाना कलमञ्जीरञ्जिनी अमेयविक्रमाक्रूरा सुन्दरी सुरसुन्दरी वन्दुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी महेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा सर्ववाहनवाहना निशुम्भशुम्बहननी महिषासुरमर्दिनि मधुकैडभहन्त्री च चण्डमुण्डविनाशिनि सर्वासुरविनाशा च सर्वदानावघातिनि सर्वशास्त्रमयी सत्या सर्वाशस्त्रधारिणी तथा अनेकसहस्रहस्ता च अनेकशस्त्रस्य धारिणी कुमारी चैककन्या च यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदुतीकराली च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं पठे नित्यं दुर्गानाम सताष्टकं नासाध्यं विधते देवी त्रिशूलोके सुपार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतीं कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नामशताष्टकं तस्य सिद्धि भवे देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात् गोरोचनालक्तकुम्कुमेन् सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवे सदा धारयते पुरारिः भौमावस्यानि निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् ईश्वरुवाच शतनाम प्रवक्ष्यामि स्वकमलानने यस्य प्रसादमात्रेण दुर्गाप्रीता भवे सति ॐ सती, सती सार्वी भवप्रीता भा भवानी भवमोचनी आर्यदुर्गा त्रिनेत्रा शूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयि सत्ता सत्यानन्दस्वरूपिणी भावनी भाव्या, भव्या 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 सदा गतिः शाम्भवी देवमाता चिन्ता रत्नप्रिया सदा सर्वविद्या दक्ष कन्या दक्ष अपर्णानेकवर्णा च पाटला पाटलावती पटाम्बरपरिधाना कलमञ्जीरञ्जिनी अमेयविक्रमाक्रूरा सुन्दरी सुरसुन्दरी वन्धुर्गा च मातङ्गी मतङ्गमुनिपूजिता ब्राह्मी महेश्वरी चेन्द्री कौमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा सर्ववाहनवाहना निशुम्भशुम्बहननी महिषासुरमर्दिनी मधुकैडन्त्री च चण्डमुण्डविनाशिनी सर्वासुरविनाशा च सर्वदानावघातिनी सर्वशास्त्रमयी सत्या सर्वा तथा अनेकशस्त्रहस्ता च अनेकशस्त्रस्य धारिणी कुमारी चैककन्या च कौसोरीयुवतीयतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा महोदरी मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदुतीकराली च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं पठे नित्यं दुर्गाणां सताष्टकं नासाध्यं विधते देवी त्रिशू लोकेषु पार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतिं कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीम् पूजयेत् परया भक्त्या शताष्टकं तस्य सिद्धि देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ती राज्यश्रियमवाप्नुयात् गोरोचनालक्तकुम्कुमेन् सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवे सदा धारयते पुरारिः भौमावस्यानि निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् ईश्वरुवाच शतनाम प्रवक्ष्यामि श्रीनुस्वकमलानने यस्य प्रसादमात्रेण दुर्गाप्रीता भवेत् सती ॐ सती साध्विभवप्रीता भवानी भवमोचनी जया त्रिनेत्रा त्रिनेत्राशूलधारिणी पिनाकधारिणी चित्रा चण्डघण्टामहातपः मनोबुद्धिरहङ्कारा चित्तरूपा चिता चितिः सर्वमन्त्रमयि सत्ता सत्यानन्दस्वरूपिणी अनन्ताभावनी भव्या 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 सदा गतिः शाम्भवी देवमाता चिन्ता रत्नप्रिया सदा सर्वविद्या दक्षकन्या दक्षयज्ञविनाशिनी अपर्णानेकवर्णा च पाटलापाटलावती पटाम्बरपरिधाना कलमञ्जीरञ्जिनी अमेयविक्रमाक्रूरा सुन्दरी सुरसुन्दरी वन्दुर्गा च मातङ्गी मतङ्गमुनिपूजिता महेश्वरी चेन्द्री कुमारी वैष्णवी तथा चामुण्डा चैव वाराही लक्ष्मीश्च पुरुषाकृतिः विमलोत्कर्षिणी ज्ञाना क्रिया नित्या च बुद्धिदा बहुला बहुलप्रेमा सर्ववाहनवाहना निशुम्बशुम्बहननि महिषासुरमर्दिनि मधुकैडभहन्त्री च चण्डमुण्डविनाशिनि सर्वासुरविनाशा च सर्वदानावघातिनि सर्वशास्त्रमयि सत्या सर्वाशस्त्रधारिणी तथा अनेकस्रहस्ता च अनेकशस्त्रस्य धारिणी कुमारी चैककन्या च यतिः अप्रौढा चैव प्रौढा च वृद्धमाता बलप्रदा मुक्तकेशी घोररूपा महाबला अग्निज्वाला रौद्रमुखी कालरात्रिस्तपस्विनी नारायणी भद्रकाली विष्णुमाया जलोदरी शिवदुतीकराली च अनन्ता परमेश्वरी कात्यायनी च सावित्री प्रत्यक्षा ब्रह्मवादिनी य इदं पठे नित्यं दुर्गानाम सताष्टकं नासाध्यं विधते देवी त्रिशूलोके सुपार्वती धनं धान्यं सुतं जायां हयं हस्तिनमेव च चतुर्वर्गं तथा चान्ते लभेन मुक्तिं च शाश्वतीं कुमारीं पूजयित्वा तु ध्यात्वा देवीं सुरेश्वरीं पूजयेत् परया भक्त्या पठेन्नामशताष्टकं तस्य सिद्धि भवे देवी सर्वैः सुरवरैरपि राजानो दासतां यान्ति राज्यश्रियमवाप्नुयात् गोरोचनालक्तकुङ्कुमेन् सिन्दूरकर्पूरमधुत्रयेण विलिख्य यन्त्रं विधिना विधिज्ञो भवे सदा धारयते पुरारिः भौमावश्यानि निशामग्रे चन्द्रे शतभिषां गते विलिख्य प्रपठेत् स्तोत्रं स भवेत् सम्पदां पदम् इति श्रीविश्वसारतन्त्रे दुर्गाष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्